श्रीहरिः श्रीगणेशाय नमः। रुद्राष्टाध्याये प्रथमोऽध्यायः। श्रीगणेशाय नमः। हरिः ॐ। गणानां त्वा गणपतिग्वं हवामहे प्रियाणां त्वा प्रियपतिग्वं हवामहे निधीनां त्वा निधिपतिग्वं हवामहे वसु मम आहमजानि गर्भधमा त्वमजाषि गर्भधम् गायत्री त्रिष्टुपजागति अनुष्टुप्पन्त्याशः बृहत्स्नेहातकुपशूचिभिः शम्यन्तु तवा द्विपदा जाश्च तुक्पदा त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः शोचिभिः शम्यन्तु तवा सहस्तोमाः सह छन्दश आवृतः सह प्राम रेखयः सप्तदेव्याः पूर्वैखां पन्था मनुदृश्यधीरा अनुबालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमन् ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिखिनो यज्ञे कृण्वन्ते वेदथे गोधीराः यदपूर्वं यच्छमन्तः प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरामृतं प्रजासो यशमान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्द्रिजः सामयजो ग्वङ्खे यस्मिन्न प्रतिष्ठिता रथना भाविभाराः यस्मिंश्चित्तग्वं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवयन्मनुख्याने नीयते भेषो विपार्जिन इव हृत्प्रतिष्ठन् जदजिरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ।